प्रथमोपदेशः। श्री आदिनाथाय नमोऽस्तु तस्मै येनोपदिष्टा हठयोगविद्या विभ्राजते प्रोन्नतराजयोगम् आरोढुमिच्छोरधिरोहिणीव। प्रणम्य श्रीगुरुं नाथं स्वात्मरामेण योगिना केवलं राजयोगाय हठविद्योपदिश्यते। भ्रान्त्या बहुमतध्वान्ते राजयोगमजानतां हठप्रदीपिकां धत्ते स्वात्मरामः कृपाकरः। हठविद्यां हि मत्स्येन्द्र गौरक्षाद्या विजानते स्वात्मरामोऽथवा योगी जानीते तत्प्रसादतः। श्री आदिनाथ मत्स्येन्द्र शावरानन्दभैरवः चौरङ्गी मीनगोरक्ष विरूपाक्ष बिलेशयः मन्थानुभैरवो योगी सिद्धिर्बुद्धश्च कन्थडिः कोरण्टकः सुरानन्दः सिद्धपादश्च चर्पटिः कानेरिपूज्यपादश्च नित्यनाथो निरञ्जनः कपालिबिन्दुनाथश्च काकचण्डीश्वराव्ययः अल्लामः प्रभुदेवश्च घोडचोली च टिण्टिणिः भानुकीनारदेवश्च खण्डः कापालिकस्तथा इत्यादयो महासिद्धा हठयोगप्रभावतः खण्डयित्वा कालदण्डं ब्रह्माण्डे विचरन्ति ते। अशेषतापतप्तानां समाश्रयमठो हठः अशेषयोगयुक्तानामाधारकमठो हठः। हठविद्यापरं गोप्या योगिना सिद्धिमिच्छता भवेद्वीर्यवती गुप्ता निर्वीर्या तु प्रकाशिता। सुराज्यधार्मिके देशे सुभिक्षे निरुपद्रवे धनुः प्रमाणपर्यन्तं शिलाग्निजलवर्जिते एकान्ते मठिकामध्ये स्थातव्यं हठयोगिना अल्पद्वारमरन्ध्रगर्तविवरं नात्युच्चनीचायतं सम्यग् गोमयसान्द्रलिप्तं ममलं निःशेषजन्तुज्झितं बाह्ये मण्डपवेदिकूपरुचिरं प्राकारसंवेष्टितं प्रोक्तं योगमठस्य लक्षणमिदं सिद्धैर्हठाभ्यासिभिः। एवं विधे मठे स्थित्वा सर्वचिन्ताविवर्जितः गुरूपदिष्टमार्गेण योगमेव समभ्यसेत्। अत्याहारः प्रयासश्च प्रजल्पो नियमाग्रहः जनसङ्गश्च लौल्यं च षड्भिर्योगो विनश्यति। उत्साहात् साहसाद्धैर्यात् तत्त्वज्ञानाच्च निश्चयात् जनसङ्गपरित्यागात् षड्भिर्योगः प्रसिद्ध्यति। अथ यमनियमः अहिंसा सत्यमस्तेयं ब्रह्मचर्यं क्षमा धृतिः दयार्जवं मिताहारः शौचं चैव यमादश तपः सन्तोष आस्तिक्यं दानमीश्वरपूजनं सिद्धान्तवाक्यं श्रवणं ह्रीमती च तपोहुतं नियमादश सम्प्रोक्ता योगशास्त्रविशारदैः। अथ आसनं हठस्य प्रथमाङ्गत्वादासनं पूर्वमुच्यते कुर्यादासनं स्थैर्यम् आरोग्यं चाङ्गलाघवं वसिष्ठाद्यैश्च मुनिभिर्मत्स्येन्द्राद्यैश्च योगिभिः अङ्गीकृतान्यासनानि कथ्यन्ते कानिचिन्मया जानुर्वोरन्तरे सम्यक् कृत्वा पादतले उभे ऋजुकायः समासीनः स्वस्तिकं तत्प्रचक्षते सव्यदक्षिणगुल्फं तु पृष्ठपार्श्वे नियोजयेत् दक्षिणेऽपि तथा सव्यं गोमुखं गोमुखाकृतिः एकं पादं तथैकस्मिन् विनश्येदुरुणि स्थिरम् इतरस्मिंस्तथा चोरुं वीरासनमितीरितं गुदं निरुध्य गुल्फाभ्यां व्युत्क्रमेण समाहितः कूर्मासनं भवेदेततिति योगविदो विदुः। पद्मासनं तु संस्थाप्य जानुर्वोरन्तरे करौ निवेश्य भूमौ संस्थाप्य व्योमस्थं कुक्कुटासनं कुक्कुटासनबन्धस्थो दौर्भ्यां सम्बध्य कन्धरां भवेत् कूर्मवदुत्तान एतदुत्तानकूर्मकं पादाङ्गुष्ठौ तु पाणिभ्यां गृहीत्वा श्रवणावधि धनुराकर्षणं कुर्यात् धनुरासनमुच्यते। वामोरुमूलार्पितदक्षपादं जानुर्बहिर्वेष्टितवामपादं प्रगृह्य तिष्ठेत् परिवर्तिताङ्गः श्रीमत्स्यनाथोदितमासनं स्यात्। मत्स्येन्द्रपीठं जठरप्रदीप्तिं प्रचण्डरुग्मण्डलखण्डनास्त्रम् अभ्यासतः कुण्डिलिनीप्रबोधं चन्द्रस्थिरत्वं च ददामि पुंसां प्रसार्य पादौ भुवि दण्डरूपौ दौर्भ्यां पदाग्र द्वितीयं गृहीत्वा जानुपरिन्यस्तललाटदेशो वसेदिदं पश्चिमतानमाहु।
इति पश्चिमतानमासनाग्रयं पवनं पश्चिमवाहिनं करोति उदयं जठरानलस्य कुर्यादुदरे कार्श्यमरोगतां च पुंसां धरामवष्टभ्यकरद्वयेन तत्कूर्परस्थापितनाभिपार्श्वः उच्चासनो दण्डवदुत्थितः खेमायूरमेतत् प्रवदन्ति पीठं हरति सकलरोगानाशु गुल्मोदरादीन् अभिभवति च दोषानाशनं श्रीमयूरं बहुकदशनभुक्तं भस्म कुर्यादशेषं जनयति जठराग्निं जारयेत् कालकूटम् उत्तानं शववद्भूमौ शयनं तच्छवासनं शवासनं श्रान्तिहरं चित्तविश्रान्तिकारकं चतुरशीत्यासनानि शिवेन कथितानि च तेभ्यश्चतुष्कमादाय सारभूतं ब्रवीम्यहं सिद्धं पद्मं तथा सिंहं भद्रं वेति चतुष्टयं श्रेष्ठं तत्रापि च सुखे तिष्ठेत् सिद्धासने सदा। अथ सिद्धासनं योनिस्थानकमङ्घ्रिमूलघटितं कृत्वा दृढं विन्यसेत् मेढ्रे पादमथैकमेव हृदये कृत्वा हनुं सुस्थिरं स्थाणुः संयमितेन्द्रियोचलदृशा पश्येद्भ्रुवोरन्तरं ह्येतन्मोक्षकपाटभेदजनकं सिद्धासनं प्रोच्यते मेढ्रादुपरि विन्यस्य सव्यं गुल्फं तथोपरि गुल्फान्तरं च निक्षिप्य सिद्धासनमिदं भवेत् एतत् सिद्धासनं प्राहुरन्यवज्रासनं विदुः मुक्तासनं वदन्त्येके प्राहुर्गुप्तासनं परे यमेष्विव मिताहारं महिंसा नियमेष्विव मुख्यं सर्वासनेष्वेकं सिद्धासनं विदुः चतुरशीतिपीठेषु सिद्धमेव सदाभ्यसेत् द्वासप्ततिसहस्राणां नाडीनां मलशोधनम् आत्मध्यायीमिताहारी यावद्12 सदा सिद्धासनाभ्यासाद् योगिनिष्पत्तिमाप्नुयात् किमन्यैर्बहुभिः पीठैः सिद्धे सिद्धासने सति प्राणानिले सावधाने बद्धे केवलकुम्भके उत्पद्यते निरायासात् स्वयमेवोन्मनीकला तथैकास्मिन्नेव दृढे सिद्धे सिद्धासने सति बन्धत्रयमनायासात् स्वयमेवोपजायते नासनं सिद्धसदृशं न कुम्भः केवलोपमः न खेचरी समामुद्रा न नादसदृशो लयः। अथ पद्मासनं वामोरुपरि दक्षिणं च चरणं संस्थाप्य वामं तथा दक्षिणोरुपरि पश्चिमेन विधिना धृत्वा कराभ्यां दृढम् अङ्गुष्ठौ हृदये निधाय चिबुकं नासाग्रमालोकयेत् एतद्व्याधिविनाशकारि यमिनां पद्मासनं प्रोच्यते। उत्तानौ चरणौ कृत्वा उरुसंस्थौ प्रयत्नतः उरुमध्ये तथोत्तानौ पाणि कृत्वा ततो दृशौ नासाग्रे विन्यसेद्राजद् अन्तमूले तु जिह्वया उत्तम्भ्य चिबुकं वक्ष्यः युत्थाप्य पवनं शनैः इदं पद्मासनं प्रोक्तं सर्वव्याधिविनाशनं दुर्लभं येन केनापि धीमता लभ्यते भुवि कृत्वा सम्पुटितौ करौ दृढतरं बद्धा तु पद्मासनं गाढं वक्षसि सन्निधाय चिबुकं ध्यायंश्च तच्चेतसि वारं वारमपानमूर्ध्वमनिलं प्रोत्सारयन् पूरितं न्यचन् प्राणमुपैति बोधमतुलं शक्तिप्रभवान्नरः। पद्मासने स्थितो योगी नाडीद्वारेण पूरितं मारुतं धारयेद्यस्तु स मुक्तो नात्र संशयः। अथ सिंहासनं गुल्फौ च वृषणस्याद्यः सीवन्त्यः पार्श्वयोः क्षिपेत् दक्षिणे सव्यगुल्फं तु दक्षगुल्फं तु सव्यके हस्तौ तु जान्वोः संस्थाप्य स्वाङ्गुलिः सम्प्रसार्य च व्यात्तवक्तो निरीक्षेत नासाग्रं सुसमाहितः सिंहासनं भवेदेतत् पूजितं योगिपुङ्गवैः बन्धत्रितयसन्धानं कुरुते चासनोत्तमम्। अथ भद्रासनं गुल्फौ च वृषणस्याधः सीवन्त्यः पार्श्वयोः क्षिप्ते सव्यगुल्फं तथा सव्ये दक्षगुल्फं तु दक्षिणे पार्श्वपादौ च पाणिभ्यां दृढं बद्धा सुनिश्चलं भद्रासनं भवेदेतत् सर्वव्याधिविनाशनं गौरक्षासनमित्याहुर्हृदं वै सिद्धयोगिनः
एवमासनबन्धेषु योगीन्द्रो विगतश्रमः अभ्यस्यन्नाडिकाशुद्धिं मुद्रादीपवनीक्रियाम् आसनं कुम्भकं चित्रं मुद्राख्यं करणं तथा अथ नादानुसन्धानमभ्यसानुक्रमो हठे ब्रह्मचारी मिताहारी त्यागी योगपरायणः अब्दादूर्ध्वं भवेत् सिद्धो नात्र कार्या विचारणा सुस्निग्धः मधुराहारश्चतुर्थांशः विवर्जितः भुज्यते शिवसम्प्रीत्यै मिताहारः स उच्यते कट्वम्लतीक्ष्णलवणोष्णहरितशाक सौवीरतैलतिलसर्षपमध्यमत्स्यान् आजादिमांसदधितक्रकुलोत्थकोल पिण्याकहिङ्गुलशुनाद्यमपथ्यमाहु भोजनमाहितं विद्यान् पुनरस्योष्णीकृतं रुक्षम् अतिलवणम् अम्लयुक्तं कदशनशाकोत्कटं वर्ज्यं वह्नि स्त्रीपथि सेवनामादौ वर्जनमाचरेत् तथा हि गोरक्षवचनं वर्जयेद्दुर्जनप्रान्तं वह्नि स्त्रीपथि सेवनं प्रातः स्नानोपवासादिकायक्लेशविधिं तथा गोधूमशालीयवषष्टिकशोभनान्नं क्षीराज्यखण्डनवनीतसितामधूनि शुण्ठीपटोलकफलादिकपञ्चशाकं मुद्गादिदिव्यमुदकं च यमीन्द्रपथ्यं पुष्टं सुमधुरं स्निग्धं गव्यं धातुप्रपोषणं मनोभिलषितं योग्यं योगी भोजनमाचरेत् युवो वृद्धोऽतिवृद्धो वा व्याधितो दुर्बलोऽपि वा अभ्यासात् सिद्धिमाप्नोति सर्वयोगेष्वतन्द्रितः क्रियायुक्तस्य सिद्धिः स्यात् क्रियस्य कथं भवेत् न शास्त्रपाठमात्रेण योगसिद्धिः प्रजायते न वेषधारणं सिद्धेः कारणं न च तत्कथा क्रियैव कारणं सिद्धेः सत्यमेतन्न संशयः पीठानि कुम्भकाश्चित्रा दिव्यानि करणानि च सर्वाण्यपि हठाभ्यासे राजयोगफलावधि। ॐ